अवतु माम् अवतु वक्तारा। ओम शांति शांति शांति। श्यामः वर्णस्वरः मात्राबलं नाम संतानः इत्युक्तशिक्षाध्यायः। सहनौ यशः सहनौ ब्रह्मवक्षसं इति मामहासंहिताः एवमेतामहासंहिता व्याख्याता वेदा संदीयते प्रजया पशुभिः ब्रह्मवर्चसेन अन्नाद्येन सुवर्ग्येन लोकेन यस्कन्दतां वृषभो विश्वरूपः तन्दोभ्यो नमृताः सम्भवूव महेन्द्रो मेषः स्वाहा। आमायन्तु ब्रह्मचारिणः स्वाहा यशोजनीसानि स्वाहा वेयान्वस्य सोसानि स्वाहा तन्भावः प्रविशानि स्वाहा समावः प्रविश स्वाहा तस्मिन् सहस्रसारेन्द्रे पूरिदिवा भुवैदिवायुः सुवैद्यादित्यः हरैति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिषन्ति महीयन्ते पूरिदिवारुषः भुवैति सुवैति योगुंसि महैति ब्रह्म ब्रह्मणा वाव सर्वे महीयन्ते पूरिति वै प्राणोदानः समानः चक्षुश्च ब्रह्मणो वाक्तः तत्सर्वभागं दग्धस्रावास्ति मध्या एतदि विजायन्सिरवोचत् कान्तं वा इदगुं सर्वः कान्तेनैव कान्तग्ः शृणोतीति ओमिति ब्रह्म ओमिति इदगुं सर्वः ओमित्येतदनुकृतिः भवाभ्यो श्रावयेन प्रमदितव्यं भूज्यैन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवभूतकार्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवत्सानि कर्माणि तानि सेवितव्यानि नो वितराणि।